श्री हनुमत स्तोत्र। नमो हनुमते तुभ्यं नमो मारुतसूनवे। नमः श्रीराम भक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे। लङ्काविदाहनार्थाय हेलासागरतारिणे। सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः। मेघनादमखध्वंस कारिणे ते नमो नमः। अशोकवनविध्वंस कारिणे भयहारिणे। वायुपुत्राय वीराय आकाशोदरगामिने। वनपालशिरश्छेद लङ्काप्रासादभञ्जिने। ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे। सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे। लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने। रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरोघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शास्त्रास्त्राघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे। परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे। पयः पाषाणतरण कारणाय नमो नमः। बालार्कमण्डलग्रास कारिणे भवतारिणे। नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे। प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने। करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने। कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे। भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने। किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे। सदा वनफलाहार संतृप्ताय विशेषतः। महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने। सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि। दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे। राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च। जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे। पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः। तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः। सर्वदा वै त्रिकालं च पठनीयमिदमस्तव। सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा। विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं। ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। श्री हनुमद्रक्षा स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शङ्खलहारटङ्कं। ददानमच्छाच्छ सुवर्णवर्णं
भजे ज्वलतकुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयम् वरदम् दोर्भ्याम् कलगे मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणको दण्डम् हनुमन्तम् विचिन्तये स्फटिकाभम् स्वर्णकान्तिम् द्विभुजम् च कृताञ्जलिम् कुण्डलद्वय संशोभि मुखाम्भोजम् हरिम् भजे। श्रीर्णमोजगमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् तरणि गर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेश मनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्य दुःखेन शत्रूणां च भयात्तदः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ
प्राणदाय नमो नमः। परसैन्यबलघनाय शास्त्रास्त्राग्नाय ते नमः। विषगनाय द्विषगनाय ज्वरगनाय च ते नमः। महाभयरिपुगनाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः। बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। श्री हनुमद्रक्षा स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्पिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदार भुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलगे मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। श्रीर्णमोजगमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव
सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् तरणी गर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तदः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तःकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शास्त्रास्त्राघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु
संग्रामे जयदायिने किलकिला बुबुकोच्चार घोर शब्दकराय च सर्पाग्निव्याधि संस्तंभ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषेस्थावर जंगमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। श्री हनुमद्रक्षा स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्पिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदार भुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलगे मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वय संशोभि मुखाम्भोजं हरिं भजे। श्रीर्णमोजगमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्य दुःखेन शत्रूणां च भयात्ततः
एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतम् महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः। मेघनादमखध्वंस कारिणे ते नमो नमः। अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरोघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शास्त्रास्त्राघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः। बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदमस्तव सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। श्री हनुमद्रक्षा स्तोत्रम् वामे करे वैरिभिदं वहन्तं
शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्पिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलगे मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तये स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। श्रीर्णमोजगमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवन विध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने
रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋक्षवानरवीरोघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शास्त्रास्त्राघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः। बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु संग्रामे जयदायिने किलकिलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि। दिव्ये भूतभये व्याधौ विषे स्थावर जंगमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः। श्री हनुमद्रक्षा स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्पिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदार भुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलगे मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। श्रीर्णमोजगमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः
धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजापीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्तदः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शास्त्रास्त्राघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय सर्वक्लेशहराय च
स्वाम्याज्ञा पार्थ संग्राम संख्ये संजय धारिणे भक्तांत दिव्यवादेषु संग्रामे जयदायिने किलकिला बुबुकोच्चार घोर शब्द कराय च सर्पाग्निव्याधि संस्तंभ कारिणे वनचारिणे सदा वन फलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंह व्याघ्रादि चौरेभ्यः स्तोत्र पाठात् भयं नहि दिव्ये भूत भये व्याधौ विषे स्थावर जंगमे राजशस्त्र भये चोग्रे तथा ग्रह भये सुच जले सर्वे महावृष्टौ दुर्भिक्षे प्राण संप्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषण कृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्ध्यस्तत्करे स्थिताः श्री हनुमद रक्षा स्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्पिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदार भुजविक्रमम् कंदर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलगे मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वय संशोभि मुखाम्भोजं हरिं भजे श्रीर्णमोजगमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि
त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतम् महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तकुलच्छेद कारिणे ते नमो नमः मेघनादमखध्वंस कारिणे ते नमो नमः अशोकवनविध्वंस कारिणे भयहारिणे वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलतकनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातशतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋक्षवानरवीरोघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शास्त्रास्त्राघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रास कारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमाया विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षो भूतवदार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि दिव्ये भूतभये व्याधौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमतस्तव पाठतः सर्वदा वैत्रिकालं च पठनीयमिदमस्तव सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तारक्षेण समुदीरितं ये पठिष्यन्ति भक्त्या वै
सिद्ध्यस्तत्करे स्थिताः। श्री हनुमद्रक्षा स्तोत्र वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छ सुवर्णवर्णं भजे ज्वलतकुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्पिषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलगे मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनुमन्तं विचिन्तये स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभि मुखाम्भोजं हरिं भजे। श्रीर्णमोजगमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामास्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा।